व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभप्लावयन्माम् आविर्भूयाद्नरकमहिमा मानसे वागधीश। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकस्य डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। पूर्वदिने तत्र ह्रस्वोनपुंसके प्रातिपदिकस्य इति सूत्रस्य व्याख्यानं सम्पन्नम् अभवत्। अद्य गोस्त्रियोरुपसर्जनस्य इति सूत्रविषये चिन्तनं भवति। गोस्त्रियोरुपसर्जने इति यत् सूत्रं वर्तते तस्य किं तात्पर्यं कश्चार्थः इति तावत् पूर्वमुच्यते। गोस्त्रियोरुपसर्जनस्य इत्यत्र प्रातिपदिकस्य इत्यस्य अनुवृत्तिर्भवति। गो इति स्वरूपेण ग्रहणं वर्तते। स्त्री इत्पदेन स्त्रीप्रत्ययस्य ग्रहणं भवति। यतोहि अत्र स्वरितत्वात् अत्र स्त्रीप्रतिज्ञाबलात् अत्र स्त्रीप्रतिज्ञे स्त्रीप्रत्ययानामेव ग्रहणं भवति। अत्र गो शब्दः स्त्रीप्रत्ययान्तशब्दः यदा उपसर्जनं भवति तस्यैव ग्रहणमत्र वर्तते। फलतः अत्र उत्सर्जनग्रहणं तत्र गो शब्दस्य स्त्रीप्रत्ययान्तस्य च विशेषणं भवति। तेन उपसर्जनस्य गोः उपसर्जनस्य स्त्रीप्रत्ययान्तस्य इत्यर्थः जायते। अत्र स्त्रीप्रत्यय विषये गो शब्द विषये च अत्र तदन्त्यविधिः भवति। यतोहि प्रातिपदिकस्य इति अत्र विशेष्यं वर्तते। विशेषणं च भवति गो शब्दः स्त्रीप्रत्ययशब्दः। तेन उपसर्जनस्य गोशब्दान्तस्य स्त्रीप्रत्ययान्तस्य च उपसर्जनस्य स्त्रीप्रत्ययस्य च ह्रस्वः भवति। एवमेव तत्र अर्थः एतस्य वर्तते इति प्रतिपादयति काशिकाकारः। उत्सर्जन गोशब्दः शब्दान्तस्य उत्सर्जन स्त्रीप्रत्ययान्तस्य च प्रातिपदिकस्य ह्रस्वो भवति। उदाहरणानि एतत् सूत्रस्य तत्र दत्तानि सन्ति। गोशब्दस्य चित्रगुः शवलगुः स्त्रीप्रत्ययान्तस्य निष्कौशाम्बिः निर्वाराणसीः अतिखट्वः अतिमालाः। अत्र उपसर्जनस्य इति कथनं किमर्थं वर्तते तदर्थम् उच्यते चेत् उत्सर्जन इति पदं न स्यात् तर्हि राजकुमारी इत्यत्रापि ह्रस्वः स्यात्। अत्र एवं रूपेण भूयान् विचारः अत्र भवति। भाष्ये किम् एतद् विषये विचारितमस्ति तत्र तावत् विचारयामः। गोस्त्रियोरुपसर्जनस्य इति वार्तिकव्याख्यानावसरे वार्तिककारेण एकं वार्तिकम् उपन्यस्तं घोटाङ्ग्रहणं कृन्निमित्त्यर्थम्। अत्र गोस्त्रियोरुपसर्जनस्य अत्र स्त्री शब्दं विहाय
अत्र गोटांगुपसर्जनस्य या गोटांगोपसर्जनस्य इति सूत्रं करणीयम्। अत्र प्रश्नः भवति, गोशब्द विषये तु ज्ञायते, किन्तु टांग इत्यस्य किं तात्पर्यम्? उच्यते टांग इति प्रत्याहार ग्रहणम्। प्रत्याहार विषयेपि कश्चन नियमः भवति, यत्र सर्वे सहैपठिताः भवन्ति तत्रैव प्रत्याहारादिकं गृह्यते। यथा अयुण् इत्यादि अणादि प्रत्याहाराः भवन्ति। एवमेव सौजस्मौट् इत्यत्र सुप्रत्याहारः भवति, तिप्तझि इत्यत्र तिङ् प्रत्याहारः भवति। तथैव अत्र कुत्र टाङ् प्रत्याहारः ग्राह्यः इति प्रश्नः जायते। अत्र उच्यते, तत्पूर्वं प्रश्नः भवति, को सन्निविष्टानां प्रत्याहारः? भाष्यकारः समाददाति, टापः प्रभृत्या स्यङः ङकारात्, अर्थात अजाद्यतश्टाप् इति टाप घटक टकारम आदाय अणियोरनार्षयोर गुरुपोत्तमयोः शं गोत्रे इति सूत्र विहित शंग प्रत्ययस्य ङकारम आदाय अत्र टांग प्रत्ययः क्रियते। यतो हि स्त्रियाम् इति सूत्रस्य यः अधिकारः भवति सः तत्र टाङ्गसिंहसामिनात् नारायण तत्र अजाद्यतष्टाप् इति सूत्रात् आरभ्य स्त्रियाम् इत्यस्य अधिकारः यद् वर्तते तत्र अजाद्यतष्टाप् इति सूत्रात् आरभ्य दैवयज्ञि शौचि वृक्षि सात्यमुग्रि काण्डे वित्तिभ्योऽन्यतरस्याम् इति यावत्, अर्थात समर्थानां प्रथमाद्मः इति सूत्रात् प्राक् स्त्रियाम् इति सूत्रस्य अधिकारः भवति। तत्र प्रथमः प्रत्ययः स्त्र्यधिकारे टाप् प्रत्ययः, अन्त्यः प्रत्ययः भवति एतस्मिन् अधिकारे शङ् प्रत्ययः। तेन टाङ् इति प्रत्याहारेण समेषामपि टावादीनां प्रत्ययानां ग्रहणं भवति। तेषां तत्र ह्रस्व विधानम् सूत्रेण स्यात्। एतदर्थम् अत्र टाङ् ग्रहणं कर्तव्यम्। अत्र प्रश्नः भवति, यदा गोस्त्रीरुपसर्जन इत्यस्य स्त्री शब्देन समेषां स्वतः ग्रहणं भवति तर्हि टाङ् ग्रहणस्य का आवश्यकता इत्यपि प्रश्नः भवितुमर्हति। यतो हि यत्र टाङ् इति ग्रहणेन तत्र केवलं त्रिमात्रिकं स्वरूपं सिद्ध्यति टाङ् इत्यस्य। स्त्रियः इत्यस्य ग्रहणे अत्र तदपेक्षया अधिकाः मात्राः भवन्ति इति कृत्वा टाङ् ग्रहणे लाघवं वर्तते इति हेतोः अत्र टाङ् ग्रहणं करणीयम्। गोस्त्रीरुत्सर्जनस्य अत्र गोटाङ्गोरुत्सर्जनस्य इति सूत्रं स्यात्। एवं
प्रश्नः भवति अत्र टापः प्रवृत्त्या शङ्गः अति वदति टापः प्रवृत्त्या शङ्गो ङकारात् टाङ् प्रत्याहारः। तत्र प्रश्नः भवति टाङ् ग्रहणस्य आवश्यकता का अस्ति, किमपि अन्यत् प्रयोजनं वर्तते वा येन टाङ् ग्रहणम् आवश्यकं भवेत्, अन्यथा तु गोस्त्रीसूत्रे स्त्रियः ग्रहणं वर्तते एव। अत्रोच्यते कृन्निवृत्त्यर्थम् स्त्र्यधिकारे विहिताः ये कृत प्रत्ययाः ते न भवन्तु, ये स्त्री प्रत्ययः तेषामेव ग्रहणं भवेत्, एतदर्थम् अत्र टाङ् ग्रहणं क्रियते। कृत् स्त्रियाः धातुस्त्रियाश्च ह्रस्वत्वम् आदयति। कृत स्त्रिया धातुस्त्रिया, तो कृत स्त्रिया अर्थात कृत प्रत्ययांत यह कृत स्त्री प्रत्ययांत यह शब्द तत्र ह्रस्वः भवेत्। धातुस्त्रिया इत्यस्य किं तात्पर्यम्, यत्र धातोः यः साक्षात् स्त्री प्रत्ययः संजातः तत्र न भवेत्। अत्र उदाहरणं दत्तं वर्तते अतितन्त्रीः अतिलक्ष्मीः। अत्र किमस्ति, स्त्रियाम् इक्तिन् इति सूत्रस्य आक्रोशे नञ्यनिः इति सूत्रं यावत् अधिकारः वर्तते। फलतः स्त्रियाम् इक्तिन् इत्यधिकारे ये प्रत्ययाः भवन्ति तत्प्रत्ययान्तः सर्वे शब्दाः स्त्रीलिङ्गाः भवन्ति। स्त्रियाम् इक्तिन् इत्यस्य तत्र अधिकारी स्त्रियाम् इत्यस्य अधिकारः। अपि च उणादि प्रकरणेपि केचन एवं भूताः शब्दाः ये यत्र उणादि प्रत्ययाः स्त्र्यर्थे संजाताः तेषामपि ग्रहणं स्यात्, अन्यथा अत्र न भवितुमर्हति। यथा अत्र अतितन्त्रीः अतिश्रीः अतिलक्ष्मीः, श्रयति विष्णुम् इति श्रीः, अत्र ई प्रत्ययः। एवमेव लक्षयति पश्यति उद्योगिनम् इति लक्ष्मीः, लक्षेर्मुट् च इति सूत्रेण लक्ष्य धातु अत्र ई प्रत्ययः स्त्र्यर्थे भवति, मुडागमः भवति, तेन लक्ष्मीः इति रूपं सिद्ध्यति। एवं तत्र तन्त्रधातोः अत्र ई प्रत्यये कृते सति तन्त्रीः इति रूपं भवति। तन्त्रयति मोहयति जनान् स्वनादेन इति तन्त्रीः इति तन्त्रशब्दस्य अत्र तन्त्रधातोः अवि त्रि स्त्री तन्त्रिभ्यः ईः इति उणादिसूत्रेण अत्र ई प्रत्ययः भवति, तेन तन्त्रीः इति रूपं जायते। तो एवं तन्त्रीम् अतिक्रान्ता श्रीम् अतिक्रान्ता लक्ष्मीम् अतिक्रान्ता इति विग्रहे अतितन्त्री अतिश्री अतिलक्ष्मी एते शब्दाः भवन्ति। अत्र स्त्री प्रत्ययान्तः शब्दः भवति अतितन्त्री अतिश्री अतिलक्ष्मी। यतो अस्त्रर्थे एव अत्र त्रिषु स्थलेषु ई प्रत्ययः स्त्र्यर्थे भवति, तेन अत्र उपसर्जनत्वमपि वर्तते। उत्सर्जनत्वात् अत्र गोस्त्रीरुत्सर्जनस्य इति सूत्रेण ह्रस्वस्य यदा टाङ् ग्रहणं क्रियते तदा टाङ् प्रत्याहारे तादृशस्य ई प्रत्ययस्य तत्र प्रवेशः एव नास्ति। फलतः अत्र
अतितंत्री, अतिश्री, अतिलक्ष्मी इत्यत्र प्राप्तिरेव न स्यात् वो स्थिरोत्सर्जनसिद्ध सूत्रस्य एतदर्थम् अत्र टाङ्ग्रहणं करणीयम् इति प्रश्नः सम्यक्तया पूर्वपक्षिणा संस्थापितः। अधुना यद्यपि किञ्चित् कथनस्य तर्कदानस्य वा स्थानं न प्रतीयते, अतएव भाष्यकारः एतस्मिन् विषये किमपि समाधानं न दत्त्वा पृच्छति तत्तर्हि वक्तव्यम्। अर्थात् सूत्रस्य एवं भूतः न्यासः करणीयो वा तत्र स्त्रिय इति शब्दस्य स्थाने टाङ् ग्रहणं करणीयं वा इति प्रश्नः। भाष्यकारः कथयति न वक्तव्यम्, अत्र न वक्तव्यम्। तत्र कथं स्यात् उच्यते स्त्रीग्रहणं स्वरिष्यते, स्त्रीग्रहणमत्र स्वरिष्यते अर्थात स्त्री शब्दे अत्र स्वरितत्व प्रतिज्ञा क्रियते। तो स्वरितत्व प्रतिज्ञा विधानात् सर्वत्र स्त्री शब्दस्य अनुवृत्तिर्भवति। अधुना यद्यपि अयं विचारः बहुत्र अस्माभिः विहितः तथापि पुनः अत्र स्मार्यते। अधिकारो नाम किम्? तदा प्रायः सर्वेपि व्याख्याकाराः वदन्ति अधिकारो नाम उत्तर सूत्रेषु तत्पदानुवृत्तिः। तो तत्पदानुवृत्तिः अत्र स्यात् तर्हि अनुवृत्तिर्नाम किम्? किं तत्पदं तत्र उच्चार्यते अथवा तत्पदं संबध्य स्वीयम् अर्थं ददाति अथवा तस्य अधिकारस्य सत्वात् तत्पद निरूपित शक्तिमत्ता तस्मिन् सूत्रे तिष्ठति अथवा किंचित् अन्यद् वा भवति। एते चत्वारः पक्षाः अत्र भवन्ति अनुवृत्तिविषये। प्रथमः पक्षः तत्पदं तत्तत्सूत्रे गत्वा उच्चरितं भवति। तत्पदम् अनुवृत्त्या तत्पद निरूपित शक्तिमत्ता तत्र स्वीक्रियते अथवा किमपि अन्यत् भवति। अत्र चेत् तत्तत्पदं तत्तत्सूत्रेषु यत् अनुवर्तते तत्र किं तत्पदस्य सर्वत्र उच्चारणं भवति वा? एवं तु न दृश्यते। चेत् सर्वत्र उच्चारणमेव स्यात् तर्हि अधिकार विधानमेव व्यर्थं सर्वेषु सूत्रेषु तत्पदस्य पाठः एव भवेन्न, किन्तु पाठः नास्ति। चेदुच्यते तत्पद निरूपित शक्तिमत्ता पृथक्तया सर्वेषु स्वीक्रियते, एतदपि न भवितुमर्हति। उच्चरितः शब्दः एव प्रत्याख्यो भवति नानुच्चरितः। तो यत्र सः शब्दः उच्चरितः तत्रैव स्वनिरूपित शक्तिं तज्जन्यम् अर्थं द्योतयिष्यति। अन्येषु सूत्रेषु कथं द्योतयसि तत्र उच्चारणाभावात्। चेत् स्मरणं भवति तदपि न स्मृतस्य शब्दबोधाभावात्। न हि स्मृतं मोदकं क्षुण्णवृत्तिं कारयति तथैव अनुच्चरितं शब्दं न स्वीयम् अर्थं दर्शयति। एवं रूपेण ते अनेके पक्षाः भवन्ति अनुवृत्ति विषये। अतएव अत्र कश्चन अन्यः पक्षः स्वीक्रियते। तत्र अयमेव पक्षः शोभनः प्रतीयते
यत् स्वरितेनाधिकारः इति सूत्रेण स्वरितत्व प्रतिज्ञा बलात् तत्र सूत्रेषु यत्र तस्य पदस्य अनुवृत्तिर्भवति तत् पद निरूपित शक्तिमत्तायाः तस्मिन् सूत्रे अनुमानं विधीयते। तत् अनुमानं च स्वरितत्व प्रतिज्ञा बलात् तत्र अनुमानेनैव तादृश सूत्र निरूपित शक्तिमत्वा तस्मिन् अर्थ विशेषे सिद्ध्यति यथा अंगस्य इत्यस्य अधिकारः भवति। एवमेव तत्र सुपिचा इति सूत्रं वर्तते। तो सुपिचा इति यत् सूत्रम् अस्ति स किं करोति? तत्र अंगस्य इत्यस्य अधिकारात् कः अर्थः तत्र जायते तैव रीत्या अत्रापि समाधानं भवितुमर्हति। तत्र तावत् तत्र विचार्यते। सुविचय सूत्रस्य अर्थः अत्र कथितः वर्तते। ययादौ सुपि परे अतोंगस्य दीर्घः, अर्थात अदन्तस्य अंगस्य दीर्घः ययादौ सुपि परे। अत्र अंगस्य इति वर्तते। अत्र सूत्रे अंगस्य उच्चारणं नास्ति, किन्तु अंगाधिकारे सुपिचा सूत्रस्य पाठः वर्तते। अत्र अतो दीर्घो यै इति संपूर्णं सूत्रम् अनुवर्तते। अतः अदन्तस्य दीर्घः भवति ययादौ, अत्र सुपिचा इति सुपि परे भवति। तत्र सार्वधातुक इत्यस्य अनुवृत्ते सत्त्वा यादौ सार्वधातुके परे इति अर्थः तत्र जायते। तो अत्र यत् एतेषाम् अतो दीर्घो यै इति घटकपदानां या अनुवृत्ति अथ इति अंगस्य इत्यधिकारस्य सत्त्वात् अंगस्य इत्यनुवृत्ति, एतानि सर्वाणि अनुवृत्तानि पदानि अत्र सुपिचा इति सूत्रस्य तत्तद् पद निरूपित शक्तिमत्तायाः अत्र अनुमानं विदधति। तेन सुपिचा इति सूत्रम् अदन्ताङ्गस्य दीर्घायात् ययादौ सुपि परे इत्यर्थ विशेषे शक्तम् तादृश अर्थबोध तात्पर्येण उच्चरितत्वात् एवं रूपेण अनुमानकार अत्र जायते। तेन अनुमानेन अत्र एतदर्थ निरूपित शक्तिमत् सुपिचा इति सूत्रम् इति अनुमतिर्जायते। यथा वन्यव्याप् भूमान् पर्वतः इत्यस्य सत्त्वात् वह्निमान् पर्वतः इत्याकारका अनुमतिर्भवति, तथैव अदन्ताङ्गस्य दीर्घस्य ययादौ सुपि परे एतदर्थ निरूपित एतदर्थ व्याप्य शक्तिमान एतत् सूत्रम् इति अत्र परामर्शः भवति। तेन एतदर्थ निरूपित शक्तिमान शक्तिमत् एतत् सूत्रम् इत्थं तत्र अनुमतिर्जायते। अनेन अनुमानेनैव सुपिचा इति सूत्रस्य एतस्मिन् अर्थविशेषे शक्तिः भवति। तत्र तात्पर्यग्राहकाणि
अनुवृत्त पदानि अधिकारेण समागतानि पदानि च भवन्ति इति सिद्धान्ततया स्वीक्रियते तत्र शाब्दिकैः। अन्यथा केवलं तादृशरूपेण तस्य उच्चारणेन शाब्दबोधः न भवितुमर्हेत् तस्य पदस्य अनुवृत्तौ सहितो हि शब्दः कीदृशः शब्दः उच्चारणेनैव प्रतीयते। शब्दस्य तादृशी गतिर्नास्ति यत् कुत्रापि अन्यस्मिन् वाक्ये सः स्वयमेव गच्छेत्। एवं यद्यपि अत्र पक्षद्वयम् आम यः शक्यनुमानस्य पक्षः अस्माभिः कथितः सः कैयटस्य पक्षः वर्तते। नागेशभट्टः एतस्मिन् विषये तत्र उच्चरितः शब्दः प्रत्यायको भवति नानुच्चरितः इति पक्षं क्वचित् आश्रयति क्वचित् नाश्रयति। एतस्मिन् विषयेपि एतादृशः विचारः अत्र सञ्जातः वर्तते। स च विचारः आगतः महाभाष्ये एव। तत्र अतः तत्र एवं भूतः विचारः भीतः यत् एतत् स्वरूपं यत् वर्तते यत् स्मृतस्य शब्दोदः भवति न भवति वा तस्मिन् विषये स्वयं नागेशभट्टः स्मृत्यापि शाब्दबोधं मन्यते इति प्रतीयते। तादृश तस्य समाधानेन इत्थं प्रतीतिर्जायते। तेन तद्रीत्या तु स्मृत्यापि शाब्दबोधः भवितुमर्हति। फलतः तत्तत् अनुवृत्तमत् यत् पदं तस्मिन् सूत्रे गत्वा तन्निरूपित शक्तिं स्मारयति इति भवति। नागेशभट्टमतेन तत्र स्मृतिर्भवति शक्तेः स्मरणं तत्र यत्नरूपे शक्तेः स्मरणं भवति किन्तु अत्र कैयटमतेन तत्र तन्निष्ठशक्त्यनुमानं जायते इत्येव अत्र विषयः वर्तते। अयं पक्षः षष्ठीयस्थाने योगा इति सूत्रे निरूपितः वर्तते। तत्र यतो हि अयं विषयः समागतः षष्ठीयस्थाने योगा इति सूत्र निरूपण प्रसंगेपि अयं विषयः तत्र अस्माभिः उपस्थापितः आसीत् किन्तु यतो हि अत्र अयं विषयः पुनः अपि समागतः इति कृत्वा सः पक्षः अधुनापि अस्माभिः तत्र स्मार्यते यत् कीदृशं निरूपणं तत्र विहितं वर्तते। अत्र संप्रत्ययमात्रम् एतद्भवति न हि अनुच्चार्य शब्दं लिंगं शक्यम् आसंक्तुम् इति भाष्यपंक्ति। एतस्यां पंक्तौ साक्षादेव भाष्यकारः कथयति न हि अनुच्चार्य शब्दं लिंगं शक्यम् आसंक्तुम्। अर्थात शब्दः उच्चरितः प्रत्यायकः नानुच्चरितः इति स्वतः सिद्ध्यति। संप्रत्यय मात्रम एतद् भवति इति तत्र उच्यते। संप्रत्यय मात्रम इत्यस्य किं तात्पर्यम्? तत्र कैयटः कथयति स्वरितत्व प्रतिज्ञानात् उत्तरेषु योगेषु तस्य शब्दस्य अनुमानं भवति। स्वरितत्व प्रतिज्ञानात् उत्तरेषु योगेषु नाम सूत्रेषु तस्य शब्दस्य यस्य शब्दस्य अधिकारः शब्दस्य सूत्रस्य वाक्यस्य वा अधिकारः उत्तरसूत्रे वर्तते तत्र शब्दस्य अनुमानं भवतु नाम
तादृश शब्द निरूपित शक्तिमत्ता तस्मिन् सूत्रे अनुमीयते इत्यर्थः। लिंगासंगस्तु अनुच्चरितस्य कथं स्यात्। एवं लिंगस्यापि यत् प्रतीतिर्भवति तत्रापि लिंगबोधकस्य पदस्य तस्मिन् सूत्रे तादृश सूत्रे तत्र एक वाक्यतामादाय तन्निरूपित शक्तिमत्ता तस्य सूत्रस्य अर्थे स्वीक्रियते एवं रूपेण विचारः कश्चन अनुमान रूपः भावोपाध्यायेन कैयटेन तत्र निरूपितः। एतस्मिन् विषये कथनं वर्तते नागेशभट्टस्य उच्चरितः ये प्रत्यायकः भवति इति अणुदिसूत्रस्थ भाष्य विरुद्धम् इदम्। तस्मात् बोद्धो अनुमान पूर्वकम् उच्चारणं न तु आचार्य सिद्ध्यर्थः। बोद्धो अनुमान पूर्वकम् उच्चारणं न त्वाचार्यस्य। एतस्य किं तात्पर्यम्? तात्पर्यम् इदमेव यत् यः सूत्रकारः तस्य तु तादृश तत्तत्पद निरूपित शक्तिमत्तायाः साक्षात् सिद्धत्वात् यतो हि तादृशम् अर्थं मनसि निधायैव तस्य सूत्रस्य संरचनं पाणिनिना विहितम्। फलतः सः अनुमानं न विदधाति तस्य सूत्रस्य अर्थपरिज्ञानाय तेषां पदानाम् अनुवृत्तौ सत्यामपि। किन्तु ये अस्मत्सदृशाः बौद्धाः सन्ति ते तत्सूत्रनिशक्तिमत्तायाः यत्र अनुवृत्तानि पदानि भवन्ति तेषां पदानां तेन सूत्रेण एकवाक्यताः अपि तिस्रः सन्ति। पदैकवाक्यता, अर्थैकवाक्यता, वाक्यैकवाक्यता एवं रूपेण तिस्रः एकवाक्यताः भवन्ति। यात् कापि एकवाक्यता तत्र भवति तदा तस्य अन्वितस्य एकवाक्यस्य तादृश निरूपित शक्तिमत्ता, तादृश पद वाक्य निरूपित शक्तिमत्ता तस्मिन् सूत्रार्थे परिकल्प्यते। अतः तस्मात् बोद्धो अनुमान पूर्वकम् उच्चारणम्। तो बोद्धा अनुमान पूर्वकम् एव उच्चारणं विदधाति तस्य तत्सूत्रस्य न तु आचार्य इति नास्ति। शास्त्र प्रणयन कालिक तत्कृत लिंगासंगः एव इति एच शास्त्र वृत्तिवियोगी नान्यकृतः। अर्थात शास्त्र प्रणयन कालिक तत्कृत लिंगासंगः, तत्कृत अर्थात आचार्य कृत लिंगासंगः एव तच्च शास्त्र वृत्ति उपयोगी वर्तते न अन्यकृतः। अन्यस्य न भवति अतिप्रसंगात्। पाणिनिना तु अनुच्चारणात् शास्त्र प्रणयन काले लिंगासंज्ञः कर्तुम् अशक्यः। अर्थात पाणिनि चेत् तस्य उच्चारणं न विदध्यात् तर्हि शास्त्र प्रणयन विषये एव तत्र समर्थः स न स्यात्। अतएव अत्र भाष्ये सम्प्रत्यय मात्रम् इत्यस्य स्वरितत्वबलात् स एव उत्तरत्र इति ज्ञानं मात्रम् आचार्यकृतम्। आसंक्तुम् इति आचार्येण आसंक्तुम्। फलतः क्वचित् यद्यपि एतद् व्याख्यानं तत्र कैयट सदृशमेव प्रतीयते, अर्थात तत्र साक्षात् उच्चारणं तस्य मत्वा तस्य अर्थस्य विशेष शक्तिर्भवति। पाणिनि विषये अन्येषां समसदृशानां जनानां तादृश तेषाम् अनुवृत्तपदानां तस्मिन् सूत्रे सत्त्वात् तानि अनुवृत्तपदानि तत्र तस्य सूत्रस्य अर्थविशेषे तात्पर्यं ग्राह्यन्ति। तेन तात्पर्येण उच्चरितस्य तस्य सूत्रस्य तत्र तन्निरूपित शक्तिमत्ता अनुमीयते। एवं रूपेण
तस्य पदस्तस्य सूत्रस्य तस्मिन् अर्थे या शक्तिः तत्र अनुमानेन ज्ञायते एवं रूपेण कश्चन विचारः अनुवृत्तिविषये भवति। अतएव अत्रापि प्रतिपादयति भाष्यकारः स्त्रीग्रहणं स्वरिष्यते, अर्थात प्रत्येकं सूत्रेषु स्त्रियाम् इत्यस्य अधिकारस्य सत्त्वात् तेषां सूत्राणि यथा अजाततष्टा तत्र स्त्रीद्योत्ये टाप् स्यात्। एवं रूपेण समेषाम् अर्थः तत्र स्त्रीनिरूपितः अर्थः अर्थात् स्त्रीनिरूपिते अर्थे तस्य सूत्रस्य शक्तिर्भवति। तस्य शक्त्याश्च ज्ञानम् अनुमानेन क्रियते। अन्यथा उच्चरितः शब्दः प्रत्यायकः भवति नाम उच्चरितः तेन अजाद्यतष्टापिति सूत्रस्य केवलम् अयमेव अर्थः स्यात् यत् अजादीनाम् अजादिभ्यः अकारान्तेभ्यश्च टाप् स्यात्। किन्तु यदा स्त्रियाम् इत्यस्य अधिकारः स्वीक्रियते तो स्त्रियाम् इति अधिकरणसत्ता प्रधानं पदं यदा अजादितष्टाप् इत्यादि सूत्रेषु वर्तते तदा तन्निरूपित शक्तिमत्तायाः अनुमानम् अजादितष्टाप् इति सूत्रे तस्मिन् अर्थविशेषे भवति। फलतः अजादीनाम् अकारान्तस्य वाच्यं यत् स्त्रीत्वं तत्र दोत्ये टाप् स्यात् एतदर्थनिरूपित शक्तिमत्ता अजताष्टमी सूत्रस्य जायते एवं रूपेण तथा कल्प्यते। ताम् एव कल्पनाम् अत्र स्मारयति भाष्यकारः स्त्रीग्रहणं स्वरिष्यते अनेन। तत्र स्वरितेन अधिकारगतिर्भवति। अधिकारगतिर्नाम तन्निरूपित शक्त्यनुमानं जायते तत्तत् सूत्रेषु। स्त्रियाम् इत्येवं प्रकृत्य ये विहितः प्रकृत्य नाम स्त्रियाम् इत्यधिकार प्रकरणे ये विहितः अर्थात यैः सूत्रैः यत् यत् विधानं भवति तेषां ग्रहणं विज्ञास्यते। तेषां विषये तत्र स्त्रियाम् इत्यस्य ग्रहणं विज्ञास्यते। स्वरितेन अधिकारगतिर्भवति। अधिकारगतिर्भवति नाम तादृश अधिकारस्थ सूत्रेषु तत्पद निरूपित शक्तिमत्तायाः ज्ञानं भवति अनुमानेन इति न कुत्रापि दोषः इत्यं भवति। एवं कृत प्रत्ययेषु स्त्रियाम् इक्तिन् इत्यस्य अधिकारस्य स्थितिर्नास्ति। अतः तत्र गोस्त्रीरूपसर्जन सूत्रस्य प्रवृत्तिर्न भवति। तेन अतितन्त्रीः अतिश्रीः अतिलक्ष्मीः इत्यत्र दोषः न इत्येवं वक्तुं शक्यते। अत्र प्रश्नः भवति यत् अत्र स्त्री भवान् कथयति गोशब्दान्तस्य स्त्री प्रत्ययान्तस्य उपसर्जनस्य ह्रस्वः भवति, किन्तु तदंत विधि सर्वत्र न भवति। स्त्री प्रत्यय चानुपसर्जने न इति परिभाषा वर्तते। एतस्याः परिभाषायाः तात्पर्यं भवति तत्र स्त्री प्रत्यय अनुपसर्जने स्त्री प्रत्यय विषये तदंत विधिर्न भवति। फलतः गोस्त्रीरूपसर्जनस्य अत्र तत्र स्त्री प्रत्यय अनुसर्जने विषये तत्र न भवति, उत्सर्जने विषये भवति। एवं तदादिग्रहणं न स्यात्। तत्र यदा तदादिग्रहणं न भवति अर्थात् तदन्त विधिर्न भवति तर्हि राजकुमारीम् अतिक्रान्तः अतिराजकुमारी अतिसेनानी कुमारीम् अतिक्रान्तः अतिसेनानी कुमारी। अत्र कीदृशः स्त्री प्रत्ययः वर्तते?
अत्र उपसर्जनः स्त्री प्रत्ययः वर्तते। तो अत्र स्त्री प्रत्यये यस्मात् स विहितस्तदादिर्ग्रहणम् इति अत्र न प्राप्नोति, तर्हि अत्र स्त्री प्रत्ययान्तत्वं राजकुमारी इत्यत्र सेनानी कुमारी इत्यत्र कथं स्यात्? यदा तदन्ते विधिर् न स्यात् तत्र अतिराजकुमारी इत्यस्य ग्रहणं कथं स्यात्? अतिसेनानी कुमारी इत्यस्य ग्रहणं कथं स्यात्? तर्हि ह्रस्वः कथं स्यात्? किं समाधानम्? अत्र उच्यते स्त्री प्रत्ययेन इत्येवं तत्, अर्थात स्त्री प्रत्यय तदादि नियमाभावात् ह्रस्व सिद्धिः, अर्थात अत्र ह्रस्व सिद्धिर्या भवति तत्र यद्यपि प्रत्यय ग्रहणे तदादे तदन्तस्य ग्रहणं भवति, किन्तु स्त्री प्रत्यय विषये तदादि विधिर्नास्ति। अनुसर्जने स्त्री प्रत्यय तदादि नियमस्य सत्वात् अत्र तदन्तत्वं स्यादेव अतिराजकुमारी इत्यत्र अतिसेनानी कुमारी इत्यस्य। यदा प्रत्ययान्तत्वं स्यात् तदा स्त्री प्रत्ययान्तं मत्वा उत्सर्जनं स्त्री प्रत्ययः राजकुमारी इत्यत्र इति अतिसेनानी कुमारी इत्यत्रापि इति तस्य ह्रस्वे सति अतिराजकुमारी अतिसेनानी कुमारी इति भवति इति स्त्री प्रत्ययेन इत्येवं तत् एतस्य विषयः भवति। एवं भूतं समाधानम् एतस्य संजातम्। अधुना तत्र प्रश्नः भवति, ईयसो बहुव्रीहि पुंवत् वचनम्। अत्र किमस्ति? ईयसो बहुव्रीहो पुंवत् वचनम्, अर्थात ईयसः बहुव्रीहौ पुंवत् भावो वक्तव्यः भव्यः श्रेयस्यः अस्य बहुश्रेयसी विद्यमान श्रेयसी। अत्र एवम् अस्ति, प्रशस्य शब्दः वर्तते, अतिशयेन प्रशस्यः इति विग्रहे अत्र प्रशस्य शब्दात् द्विवचन विभज्योपते तरवीय सुनौ इति सूत्रेण अत्र ईयसुन प्रत्ययः भवति। प्रशस्य शब्दात् एकं सूत्रं वर्तते, प्रशस्यस्य श्रः इत्यनेन प्रशस्य शब्दस्य स्थाने श्र इति आदेशः भवति ईयस् इति प्रत्यये परे। तदा अत्र श्र घटकस्य अकारस्य लोपे वर्ण सम्मेलने सति श्रेयस् इति शब्दः निष्पद्यते। स्त्रीत्वविवक्षां तत्र उवितस्य इति ङीपि सति श्रेयसी इति शब्दो निष्पद्यते। तो तत्र श्रेयसी इति शब्दः यत्र वर्तते तत्र बहुव्रीहि विषये पुंवत् भावः वक्तव्यः। क्व अर्थात एतं भूतम् उदाहरणं कुत्र वर्तते? तत्र उदाहरण विषये उच्यते, भव्यः श्रेयस्यः अस्य इति बहुश्रेयसी विद्यमानाः श्रेयस्याः यस्य स विद्यमान श्रेयसी। अत्र समासः बहुव्रीहि समासः भवति। अत्र बहुव्रीहि समासस्य सत्वात् बहुव्रीहि समास विषये एव तत्र एकं सूत्रं वर्तते, पुंवत् कर्मधारय जातीय देशीयेषु। नहीं तत्र एवं नास्ति, तत्र अपरं सूत्रं वर्तते, कथयामि तावत्। एतत्तु रभसा कथितम्, अतः अत्र सूत्रमस्ति तस्मिन् विषये स्त्रियाः पुंवत् भाषित पुष्कादनु समानाधिकरणे स्त्रियामपूर्णि प्रियादिषु। अत्र इति सूत्रेण अत्र पुंवत् भावस्य प्राप्तिर्भवति। अत्र पुंवत् भावः कथं न भवति? पुं विषये ईकारः श्रूयते न तु ह्रस्वत्वं प्रतिपाद्यते। तो अत्र किं करणीयम्? तो ईयशः बहुपुंवत् भावो वक्तव्यः भव श्रेयस्य बहुश्रेयसी, तेन अत्र बहुश्रेयसी विद्यमान श्रेयसी इति भवति। चेत् अत्र पुंवत् भावः न स्यात् तर्हि बहुवी श्रेयसी विद्यमाना श्रेयसी इति रूपं स्यात्।
प्रत्ययान्तत्वात् स्त्रियः पुंवत् इत्यादि सूत्रेण उत्पन्नभावे सति अत्र बहुश्रेयसी विद्यमान श्रेयसी इति रूपं जायते। अत्र पुंवद्भावः वक्तव्यः। अत्रोच्यते पूर्वपदस्य प्रतिषेधो गो समास निवृत्त्यर्थम्। अत्र पूर्वपदस्य प्रतिषेधो वक्तव्यः। अत्र पूर्वपदस्य ह्रस्वः न भवति। तत्र श्रेयसो बहुव्रीहौ पुंवद्वचनम् इति भवति, तत्र ह्रस्वः न भवति। पूर्वपदस्य प्रतिषेधो गो समास निवृत्त्यर्थम्। पूर्वपदस्य यः प्रतिषेधः भवति, पूर्वपदस्य प्रतिषेधो वक्तव्यः। किमर्थं वक्तव्यः? गो समास निवृत्त्यर्थम्। अर्थात पूर्वे पदे वर्तमानं यत् स्त्रीलिंगं यश्च गो शब्दः तस्य ह्रस्वः न भवति इति वक्तव्यं। यथा अत्र गो समास निवृत्त्यर्थं किमर्थं वक्तव्यः? गो समास निवृत्त्यर्थं। गो समास निवृत्त्यर्थं किं तात्पर्यं? गो निवृत्त्यर्थं समास निवृत्त्यर्थं च। पूर्वपदे विद्यमानं यद् गोपदं तस्य ह्रस्वः न भवति। तत्र पूर्वपदे विद्यमानं यत् समस्तं शब्दं भवति, शब्दो भव समस्तः शब्दो भवति, तत्रापि न भवेत्। यथा तत्र गोकुलं गोक्षीरं गोपालकः, तो गवां कुलम् इति गोकुलं, गवां क्षीरम् इति गोक्षीरं, गवां पालकः इति गोपालकः। अत्र सर्वत्र पूर्वपदे विद्यमानं गोपदं वर्तते, तस्य ह्रस्वस्य प्राप्तिर्भवति। यतो हि अत्र गो इति पदं तत्र कुल विषये, क्षीर विषये, पालक विषये अत्र विशेषणं भवति। विशेषणत्वात् अयं शब्दः उपसर्जनः जायते, अतः अत्र ह्रस्वस्य प्राप्ति। एवमेव समास निवृत्त्यर्थं राजकुमारी पुत्र इत्यादि। तो राजकुमारी पुत्रः, राजकुमार्याः पुत्रः, राजकुमारी पुत्रः। अत्र पुत्र विषये राजकुमारी इति शब्दः विशेषणं भवति। एवं सेनानी कुमारी पुत्रः इत्यत्रापि कुमारी शब्दः सेनानी कुमारी इति शब्दः अत्र विशेषणं भवति। यतो हि उपसर्जनं नाम अप्रधानं, तो अप्रधानता विशेषण तत्र भवत्येव इति कृत्वा अत्र ह्रस्वस्य प्राप्तिर्भवति, तत्र ह्रस्वः न भवेत्। एतदर्थम् एतद्वाक्य अयं वाक्यविशेषः करणीयः पृथक्तया इति तत्र विचारः भवति। भाष्यकारः इत्यस्मिन् विषये पुनः अपि विचारं विदधाति। किमुच्यते समास निवृत्त्यर्थं न पुनः असमासोऽपि किंचित् पूर्वं यदर्थः प्रतिषेधः स्यात्। वस्तुतः अत्र वाक्यम् इत्थं भवेत् यत् पूर्वपदस्य च प्रतिषेधो गो समास वाक्य निवृत्त्यर्थम्। अर्थात वाक्येऽपि तत्र अप्रधानेन युक्तं यत् स्त्री प्रत्ययान्तं पदं तत्रापि ह्रस्वः भवेत्, यथा समास विषये। अतएव अत्र उच्यते किमुच्यते समास निवृत्त्यर्थमिति न पुनः असमासोऽपि किंचित् पूर्वपदं यदर्थः प्रतिषेधः स्यात्। अर्थात असमास विषयेऽपि अयं प्रतिषेधः स्यात् इति तत्र तादृशः अपि तत्र वाक्यं तादृशं वाक्यं भवेत्। अर्थात तत्र समासासमास विषयक प्रतिषेधः भवेत्। नाम अत्र उच्यते श्रियन्तस्य प्रातिपदिकस्य उपसर्जनस्य ह्रस्वो भवति इत्युच्यते। स्त्र्यन्तं यत् प्रातिपदिकम् कथं च तद्भवेत्? उपसर्जनं भवेत्, तस्य ह्रस्वः भवति इति कथयति। न चान्तरेण समासं स्त्र्यन्तं प्रातिपदिकम् उत्सर्जनं भवति। यदा समासः न भवति तो समासं विना स्त्र्यन्तं प्रातिपदिकम् उत्सर्जनं न भवति। फलतः उत्सर्जनाभावात् असमस्तं यत् स्त्र्यन्तं प्रातिपदिकम् तस्य ह्रस्वस्य प्राप्तिरेव नास्ति। प्राप्त्यभावात् तत्र प्रतिषेधस्य आवश्यकता नास्ति। उच्यते तत्र एवमपि वर्तते यथा ननु चेदमस्ति खट्वापादः मालापादः
एक देशे कृते अंतवद्भावात् प्राप्नोति। यथा खट्वापादा, खट्वायाः पादा खट्वापादा, मालायाः पादा मालापादा। अत्र किमस्ति? अत्र अत्र खट्वा इति शब्दः, माला इति शब्दः, यद्यपि समास घटकौ एतौ शब्दौ वर्तेते, तथापि अत्र एकादेशः यदा स्यात्, यदा खट्वा आपादः इति स्यात्, माला आपादः इति स्यात्, तदा खट्वा इति अत्र अकारद्वयोः यः एक अकारद्वयस्य यः एकादेशः, तत्र पूर्वान्तवद्भावात् अत्र खट्वा इत्यत्र स्त्रीत्वं साध्यते। तदा तत्र तादृशः असमस्तं मत्वा तत्र तथा भवितुमर्हति। एवं रूपेण मत्वा कस्यचन प्रश्नः यत चेदमस्ति खट्वापादा मालापादा इति एकादेशे कृते अन्तवद्भावात् प्राप्नोति, तदा उच्यते अत्र पूर्वान्तवद्भावं मत्वा अत्र पूर्वपदत्वं साध्यते, परादिवद्भावं मत्वा तत्र उत्तरपदं साध्यते। फलतः अत्र पूर्वान्तवद्भावः न भवितुमर्हति। कथम्? उभयतः आश्रयणे नान्तादिवत्। यदा उभयोः आश्रयणं भवति तदा अन्तादिवत् सूत्रस्य प्रवृत्तिर्न जायते। तो एवं अयं विचारः भवति। अग्रे तावत् पुनः विचारः भवति यत् गो निवृत्त्यर्थेन तावन्नार्थः गोन्तस्य प्रातिपदिकस्य उत्सर्जनस्य भवति इत्युच्यते, न चैतद् गोन्तम्। अत्र यत् वार्तिकं पूर्वम् आगतं पूर्वपदस्य च प्रतिषेधो गो समास निवृत्त्यर्थम्। एतस्मिन् विषये कथयति समास निवृत्त्यर्थं तु कथञ्चित् भवितुमर्हति, यत् समासे पूर्वपदम् उत्सर्जनं भवितुमर्हति। किन्तु गो शब्दः तत्र गोन्तं यत् प्रातिपदिकं तत्तावता उत्सर्जनं स्यात् तदैव ह्रस्वः भवति। अत्र गोकुलं, गोक्षीरं, गोपालकः इत्यत्र गोशब्दः तत्र उत्सर्जनः नास्ति, अथ च उत्सर्जनं भवतु नाम, किन्तु गोन्तं यत् प्रातिपदिकम्। अत्र गोकुलम् इत्यत्र गोशब्दः गोन्तः नास्ति, तर्हि तस्य प्राप्तिर्न भवति। फलतः अत्र एतस्मिन् विषये पूर्वपदस्य प्रतिषेधो गो समास निवृत्त्यर्थम् इत्यत्र गो शब्द विषये दोषः नास्ति। अत्र एवं कथितं। तत्रापि कश्चन प्रश्नः भवति यत्र आद्यन्तपदे कस्मिन् इति सूत्रेण अत्र असहायः गोशब्दः, तत्रापि गोन्तत्वस्य आरोपः स्यात्। यथा देवदत्तस्य एकेव पुत्रः सैव ज्येष्ठः स कनिष्ठः, अत्र एकस्मिन्नेव देवदत्तस्य पुत्रे तत्र ज्येष्ठत्व मध्यमत्व कनिष्ठत्वादि यथा व्यवहारः भवति, तथैव अत्र गोक्षीरं गोकुलं गोपालकः इति घटके एकस्मिन्नेव गोशब्दे गोन्तत्वव्यवहारमादाय उत्सर्जनं तु तत्र वर्तते एव इति कृत्वा गोस्त्रीरुत्सर्जनस्य प्राप्तिर्भवति। तस्य निवृत्त्यर्थं कश्चन यत्नः करणीयः इति वक्तुं शक्यते। एतस्मिन् विषये भाष्यकारः कथयति व्यविदेशद्भावो प्रातिपदिकेन। व्यविदेशद्भावः भवति, किन्तु प्रातिपदिकं विहाय अन्यत्र
विविधेष्वद्भावः एकः भवितुमर्हति। अयं गोशब्दः प्रातिपदिकसंज्ञकः वर्तते, अतः प्रातिपदिकं वर्तते। फलतः अत्र विविधेष्वद्भावेन अत्र गोत्वम् आदाय उत्सर्जनं तु तत्र वर्तते साक्षात् इति कृत्वा तस्य ह्रस्वस्य प्राप्तिः भवति इति यत् कथनं तत् तर्कसङ्गतं नास्ति इति कृत्वा गोनिवृत्त्यर्थेन तावन्नार्थः इति यत् भाष्यस्य कारस्य कथनं वर्तते तत्समीचीनमेव। यतो हि अत्र समयः सञ्जातः, यश्च विचारः अग्रे वर्तते सः समयम् अपेक्षते इति कृत्वा अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतं। यतो हि श्वः प्रतिपत्तिथिः भविता, अतः परश्वः अयं पाठः पुनः भविष्यति। साधु।